श्रीराजराजेश्वरी अष्टकम् अम्बाशाम्भवि चन्द्रमौलिरबलापर्णा क्युमा पार्वती काली हैमवती शिवात्रिनयनी कात्यायिनी भैरवी सावित्री नवयौवनाशुभकरी साम्राज्यलक्ष्मीप्रदा चिद्रूपा परदेवता भगवति श्रीराजराजेश्वरी मोहिनि देवता त्रिभुवनी ह्यानन्दसन्धायिनी वाणी पल्लवपाणि वेणुमुरली गानप्रिया लोलिनी कल्याणि ह्युडुराजबिम्बवदना धूम्राक्षसंहारिणि चिद्रूपा परदेवता भगवती श्रीराजराजेश्वरी अम्बानूपुररत्नकङ्कणधरी केयूरहारावळी जातीचम्पकवैजयन्ती लहरी ग्रैवेयकैराजिता वीणा वेणुविनोदमण्डितकरा वीरासने संस्थिता चिद्रूपा परदेवता भगवती श्रीराजराजेश्वरी अम्बारौद्रिणी बगला ज्वालामुखी वैष्णवी ब्रह्माणि त्रिपुरान्तकी सुरनुता दे दीप्यमानोज्ज्वला चामुण्डाश्रितरक्षपोषजननी दाक्षायणी वल्लभा चिद्रूपा परदेवता भगवती श्रीराजराजेश्वरी अम्बाशोलधनुः कुशाङ्कुशधरी ह्यर्थेन्दु बिम्बाधरी वाराही मधुकैटभप्रशमनि सेविता मल्लाद्यासुरमोकदैत्यदमनि माहेश्वरी चाम्बिका सिद्रूपा परदेवता भगवती श्रीराजराजेश्वरी अम्बा सृष्टिविनाशपालनकरी ह्याद्या विसंशोभिता गायत्री प्रणवाक्षरामृतरसैः पूर्णानुसन्धिकृता ओङ्कारी विनता सुतार्चितपदा क्युद्दण्डदैत्यापहा चिद्रूपा परदेवता भगवती श्रीराजराजेश्वरी अम्बा शाश्वती चागमादिविनुता ह्यार्या महादेवता या ब्रह्मादिपिपीलिकान्तजननि या वै जगन्मोहिनी या पञ्चप्रणवादिरेफजननि या चित्कलामालिनी चिद्रूपा परदेवता भगवती श्रीराजराजेश्वरी अम्बा पालितभक्तराजरचितं चाम्बाष्टकं यः पठेत् अम्बा लोलकटाक्षवीक्षललिता चैश्वर्यमव्याहतम् अम्बा पावनमन्त्रराजपठनादन्ते च मोक्षप्रदा चिद्रूपा परदेवता भगवती श्रीराजराजेश्वरी परदेवता भगवती श्रीराजराजेश्वरी इति श्रीमद् आदिशङ्कराचार्यविरचित श्रीराजराजेश्वरी अष्टकम्